ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ओम ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्।
ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्।
ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके
दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्।
ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्।
ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके
दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्। ॐ ह्रीं क्लीं क्रीं पातालकालिके दुष्टसंहारिणि सर्वशत्रून् भस्मं कुरु फट्।